श्रीकुमारस्तुति देवाऊचुः नमः कल्याणरूपाय नमस्ते विश्वमङ्गला विश्वबन्धो नमस्तेस्तु नमस्ते, नमस्ते विश्वभावना नमोऽस्तु ते दानववर्यहन्त्रे बाणासुरप्राणहराय देवा प्रलम्बनाशाय पवित्ररूपिणे नमो नमः शङ्करताततुभ्यं त्वमेव कर्ता जगतां च भर्ता त्वमेव हर्ता शुचिजप्रसीदा प्रपञ्चभूतस्तव लोकबिम्बः प्रसीदशम्भात्मज दीनबन्धो देवरक्षाकरस्वामीन् रक्षणः सर्वदा प्रभो देवप्राणावनकरप्रसीदकरुणाकरा हत्वा ते तारकं दैत्यं परिवारयुतं विभो मोचितः सकला देवः विपद्भ्या परमेश्वर इति श्रीशिवमहापुराणे रुद्रसंहितायां कुमारखण्डे द्वादशोध्याये तारकवधानन्तरं देव्यैकृतकुमारस्तुतिः